धन्यवादः कृते। इतः परं स्वागतभाषणं। तदर्थं बीए साहित्यं द्वितीयवर्षीयः अभिजित् दिनेशः समाहूयते। सर्वेषां नमस्कारः। अद्य संस्कृतदिन श्रावणपौर्णिमा विश्वे सर्वत्र वेल् संस्कृत डे आघोषः प्रचलति। तदन्य अत्र त्रिपूणितुरा संस्कृत महाविद्यालयस्य परते संस्कृत दिनाचरणं प्रचलति। कार्यक्रमेस्मिन् समुपस्थितानां सर्वेषां संस्कृत बान्धानां कृते प्रथममेव स्वागतं व्याहरामि। अद्यतन कार्यक्रमे अध्यक्षपदं कुर्वति अस्ति त्रिपूणितुरा संस्कृत महाविद्यालयस्य इदानीन्तन प्राचार्य डॉक्टर वी के अमला महाभागा। अमला महाभागा इतः पूर्वं तिरुवनन्तपुरं कलालये प्राचार्य आसीत्। पूर्वं त्रिपूणितुरायां एव प्राध्यापिका आसीत्। एतस्मिन् संदर्भे विद्यालयस्य सर्वतोमुख विकासाय सर्वदा सन्नद्धा अस्ति अमला टीचर्। अतः एतरं स्वागतम् अस्ति डॉक्टर प्रोफेसर सी जी विजय कुमार महोदय। इदम् इदानीं महर्षि पाणिनी संस्कृत विश्वविद्यालये उच्चैस्ते कुलपति रूपेण वाइस चांसलर रूपेण नियुक्तवान् अस्ति। सर्वकारद्वारा डॉक्टर सी जी विजय कुमार महोदय प्रसिद्ध संस्कृत पंडितः वाग्मी गवेषकश्च सर्वोपरि संस्कृत प्राचारक अस्ति। अस्माकम् अपरमेकं सन्तोषस्य विषयमपि ज्ञापयितुम् अस्ति। सप्तवर्षाणि यावत् पूर्वम् एक अशीतितमवर्षतः अष्टाशीतितमवर्षतः पर्यन्तं त्रिपूणितुरा कलालयस्य छात्रः अपि आसीत्। व्याकरणशास्त्रे तथा अष्टाविंशति गवेषणप्रबन्धानि एवम् उपदशजनानां पि एच् डि गैडेन्स् अष्टादश अष्टादश एम फिल गाइडेंस इत्यादि का अकादमिक कार्यमपि अति प्रसिद्धः अस्ति। देश विदेशापि संस्कृत वर्गार्थं संस्कृत प्राचरणार्थं कार्यं कुर्वन् अस्ति। कविकुल गुरु कालिदास विश्वविद्यालय रामटेक मध्ये विद्यमानस्य डिफिकल रूपेण तथा रजिस्ट्रार रूपेण च सह उत्तरदायित्वं निर्वहन् आसीत् डॉक्टर सी जी विजय कुमार महोदय। सर्वोपरि सी जी विजय कुमार महोदय संस्कृत भारती इति प्रसिद्ध संस्कृत प्राचार्यमित्य विदर्भ प्रांतस्य मुख्य सचिवः जनरल सेक्रेटरी अपि अस्ति। एतस्मिन् कार्यक्रमे तस्मै महानुभावाय सादरं स्वागतं व्याहरामि। अत्र आशंसा भाषणार्थं सर्वेषां विभागानां अध्यक्ष उपस्थितां सद्भिः तेभ्यः सर्वेभ्यः अपि स्वागतं व्याहरामि।
अत्र कार्यक्रमार्थम् उपस्थिता संस्कृत विद्यालये छात्राः एषां सर्वेषां कृते स्वागतं व्याहरामि। एतत् कार्यक्रमं द्रष्टुं श्रोतुं च समुपस्थितानां सर्वेषामपि एकवारमपि स्वागतं उक्त्वा विरामि। धन्यवादः। धन्यवादः अभिजित्। इतः परम् अध्यक्षभाषणं तदर्थम् अस्माकं प्राचार्याम् अमला महोदयां सम्प्रार्थये। सर्वेभ्यो नमः। आदरणीय महर्षि पाणिनि विश्वविद्यालयस्य कुलपतयः डॉक्टर सी जी विजयकुमार महाभागाः, कलालयस्य अस्य उपाचार्याः डॉक्टर जयप्रकाश महाभागाः, आशंसाभाषणं कर्तुं सन्निहिताः विभिन्न विभाग अध्यक्षाः, अन्ये आचार्याः, प्रिय सुहृदः तथा छात्राः, सर्वेभ्यो नमस्कारः। महोदयं आमोदस्य अभिमानस्य च विषयः। अस्माकं कार्यक्रमस्य शुभारम्भं कर्तुम् अत्र सन्निहिताः अस्य कलालयस्य पूर्वच्छात्राः डॉक्टर सी जी विजयकुमार महाभागाः दिनद्वयात् पूर्वमेव महर्षि पाणिनि विश्वविद्यालये अस्माकं सुरभारती न केवला एका भाषा, किन्तु अस्माकं संस्कृतेः अस्माकं जीवनस्य च प्राणवायुरेव भवति। अदेव तस्याः पूर्वगरिमायाः पुनस्थापनं राष्ट्रनिर्माणाय संस्कृतेः पुनरुत्थारणाय च अत्यन्तम् अपेक्षितमेव। वयं सर्वे तदर्थं दृढव्रताः भवेम। एतादृशाः समारोहाः तदर्थं निश्चयेन उपयुक्ताः भविष्यन्ति। महान् भवति सन्तोषः अस्माकम् आचार्याः छात्राः च संवत्सरोऽयं संवत्सररूपेण आचरितुं निश्चयं कृतवन्तः इति। एतदर्थं विभिन्नाः कार्यक्रमाः तैः आसूत्रिताः। तेभ्यः सर्वेभ्यः विशिष्य अस्माकम् ऐकेसी कोऑर्डिनेटर् डॉक्टर् अजिकुमार् महोदयाय हार्दिकानि अभिनन्दनानि निवेदयामि। गीर्वाण्याः तथा अस्माकं छात्राणां च उन्नमनं लक्ष्यीकृत्य आसूत्रिताः विभिन्नाः कार्यक्रमाः सम्यक् प्रचलिष्यन्ति इत्यत्र न कोऽपि अस्ति संशयः। तदर्थं भगवन्तं पूर्णत्रयीशम् भक्तुमिच्छामि। अस्माकं मुख्यप्रसङ्गं भजां श्रोतुमेव आकाङ्क्षाभरिताः भवन्ति। अत्र सन्निहिताः जनाः इति अहं सम्यक् जानामि। अत एव एकवारमपि अस्य धन्यवादान् प्रकाश्य अहं विरमामि। धन्यवादः। धन्यवादः महाशये। ततः संस्कृतपाठमन्त्रः तदर्थं बीए न्याय विभागे प्रगतवर्षीय सहिमा एएम प्रार्थ्यते। सहिमा सहिमा भगिनी सहिमा तो नास्ति किम्? सहिमा हरि ओम। अनन्तरं प्रविशतु, त्यजतु, किमपि नेट्वर्क् इश्यू स्यात्, न दृश्यते। सहिमा नास्ति, कथयतु, अग्रे कथयतु। सहिमा अस्ति, अस्ति इति दृश्यते। नेटवर्क प्रॉब्लम इति दृश्यते सहिमा।
आर्या बॉस म्यूट करो। अस्तु इदानीं कार्यक्रमस्य अस्य समुद्घाटनं कर्तुम् अत्र उपस्थितः अस्ति प्रोफेसर सीजी विजयकुमार महाशयः। एषः महाशयः त्रिपुरतर संस्कृत महाविद्यालयस्य व्याकरण विभागे अपठत्। नागपुर विश्वविद्यालये रजिस्ट्रार पदव्या विराजमानः आसीत्। इदानीं महर्षि पाणिनी विश्वविद्यालयस्य कुलपतित्वेन नियुक्तः अस्ति। एदं महान्तमाचार्यं एतस्य कार्यक्रमस्य उद्घाटनं कृत्वा भाषणं कर्तुं सामोदं सविनयं सम्प्रार्थये। धन्यवादः। मातार संसार पारं नतोहम् भगवतः महाकालेश्वरस्य चरणकमलयोः प्रणम्य अस्मिन् कार्यक्रमे समुपस्थिताः एतस्य संस्कृतमहाविद्यालयस्य प्राचार्या अमला महोदय, अन्ये अत्र उपस्थिताः IQAC संचालकः अचिकुमारः मन्मित्रम्, अन्ये विभागप्रमुखाः सर्वे मित्राणि, केचन शिष्याः, केचन छात्राः, केचन सहकार्यकर्तारः। सद्य महर्षि पाणिनि संस्कृतम् एवं वैदिकविश्वविद्यालयः इति उज्जयिनीनगरे वर्तमानस्य विश्वविद्यालयस्य बहूनि वर्षाणि नागपुरस्य समीपं रामटेक् इति प्रदेशः, रामगिरि इत्युच्यते, कालिदासस्य कालिदाससंस्कृतविश्वविद्यालयस्य आचार्यरूपेण प्रोफेसर् इति पदे अहं कार्यरतः आसम्। तत्रापि विश्वविद्यालयस्य कुलसचिवः रजिस्ट्रार् इत्युच्यते, तदपि कार्यभारं कृतवान् आसम् इदानीं गतवर्षत्रयेण। इदानीं सद्य कुलपतिरूपेण वैस् चान्सलर् रूपेण नियुक्तः। एतत्सर्वम् इदानीन्तनस्थितिः, परन्तु संस्कृतमहाविद्यालयः त्रिपुणितरसंस्कृतमहाविद्यालयः इत्युक्ते मम कृते मम बाल्यजीवनस्य स्थानमेव। यदा कदाचित् अत्र परिचयं यत् उक्तवन्तः, ते उक्तवन्तः 81 तः 88 पर्यन्तम् इति, तत्तु केवलं मम महाविद्यालयपठनकालः। परन्तु तत्रैव विद्यालये मम शिक्षणमपि अभवत्। इत्युक्ते अहं मम सप्तमकक्षातः MA पर्यन्तम्, इत्युक्ते आहत्य 14 वर्षाणि मम तस्मिन्नेव परिसरे मम जीवनमासीत्। संस्कृतमहाविद्यालय संस्कृतविद्यालयः इति तत्र, अर्थात् सप्तमकक्षायां मम पिता मां तत्र आनीय संस्कृतविद्यालये मम अड्मिशन् कारितवान्। तदारभ्य MA उत्तीर्णतापर्यन्तम् अहं तस्मिन्नेव परिसरे मम 14 वर्षाणि अहं यापितवान्। तत्र यत्किमपि जीवने अग्रे गतम्, अग्रे प्राप्तम्, अग्रे कृतं मया, तस्य पूर्णप्रेरणा मम विद्यालयस्य अस्ति। तत्र ये शिक्षकाः, ये मम आचार्याः आसन्, तेषाम् अनुग्रहः अस्ति, कृपा अस्ति, मम मित्राणां प्रेरणा अस्ति। इदानीं मां पाठितवन्तु शिक्षकेषु अध्यापकेषु तत्र अहं न पश्यामि कोऽपि अस्ति इति, परन्तु सर्वान् अहं स्मरामि। यदा मम विभागे ये पाठितवन्तः, गङ्गाधरनायर्महोदयः, कृष्णकुमारमहोदयः, वत्सलमहोदयः, तेषाम् अनुग्रहः, तेषां कृपा, ततः प्राप्ता प्रेरणा, एतद्वस्तुतः मम जीवने अहम् एतावत्पर्यन्तम् आगन्तुम् अवसरं तत्र ततः प्राप्तवान्। तस्मादहं दूरतः यदा किञ्चित् 2500 उपरि किलोमीटर् दूरे अहमस्मि, ततः इतः वस्तुतः विश्वविद्यालयस्य सर्वेषां पुरातनप्राध्यापकाणां मम इतः चरणस्पर्शः, इतः अहं नमस्करोमि। एतत् सर्वं वस्तुतः संस्कृतमहाविद्यालयेन दत्त अवसराः
इति अहं सर्वदा कार्तिक्येन एतं विषयं स्मरामि। अहं ततः वस्तुतः केरला द्विसहस्रतमे वर्षे केरलं केरलात् बहिरागतवान्। तत् पुनः नवीनमेकं प्रपञ्चं दृष्टवान्। ततः पूर्णप्रवासः। यदा भाग्यवशात् देशे सर्वत्र कुत्रचित् विदेशराष्ट्रेषु अपि प्रवासार्थम् अवसरः प्राप्तः। संस्कृतसेवार्थम् अवसरः प्राप्तः। संस्कृतसेवा वस्तुतः मम जीवने अहं कदापि टैम् टेबल् स्थापयित्वा न कृतवान्। यदा सामान्यतः मम तु टैम् टेबल् सर्वदा 24/7 आसीत्। 24/7 कार्यं कर्तुं मम स्वभावः। अहं कदापि मम जीवनं यदा विश्वविद्यालयस्य वा महाविद्यालयस्य यदा दशवादनस्य एकादशवादनस्य बेल् भवति तदनन्तरं गमनस्य बेल् भवति तदभ्यन्तरे इति अहं कदापि न चिन्तितवान्। तेन संस्कृतकार्यं न चलति इति अहम् आधिता एव ज्ञातवान्। तेन कारणेन न जानामि सर्वत्र एवमेवम् उत्तम उत्तम अवसरः। एतत् सर्वं भवतः अनन्तरम् अन्येषां ज्येष्ठानाम् अनुग्रहः। अस्मिन् सन्दर्भे भवतां महाविद्यालयस्य संस्कृतसंवत्सरस्य समुद्घाटनार्थम् अहम् आहूतः इति अत्यन्तम् आनन्दस्य विषयः। तदर्थम् अहं मम आदौ एव मम धन्यवादान् अहम् उपस्थापयामि भवतां पुरतः। वस्तुतः अहं तु तत्रत्य छात्रः एव। कुलपति वा भवतु, कुलसचिवः भवतु, महाविद्यालयस्य छात्रः अहमस्मि। तया भावनया एव अहं भवता सह किञ्चित् कालं वार्तालापं करोमि। तत्र अहं संस्कृतेनैव वक्तुं मम इच्छा अस्ति। यदि भवन्तः यदि निर्दिशन्ति चेत् अहं मलयालभाषया अपि वक्तुं शक्नोमि। तत्र समस्या नास्ति। मम तद्भवतां सूचनानुसारं करिष्यामि। यदा मम संस्कृतमपि मलयालमिव अस्ति इति अहं पश्यामि। यदि भवते कठिनता अस्ति तत्र तर्हि भवत्यापि वक्तुं शक्नोमि। अजि भवान् सूचयतु मया कया भाषया वक्तव्यम्। एवम् न मम कापि समस्या नास्ति। अन्येषां समस्या न भवतु इति अहं चिन्तयामि। सन्तोषम्। अस्तु, अहं वदामि। पश्यतु, इदानीम् एक उत्तमकालखण्डे वयं जीवामः। तस्य कारणं वदामि। संस्कृतक्षेत्रे एकं नवचैतन्यं सर्वत्र भासमानं दृश्यते। न तु केवलं केरळे, न तु केवलं भारते, तत्तु केवलं विश्वे सर्वत्र संस्कृतविषये काचित् जागरूकता जायमाना दृश्यते। तस्य प्रतिस्फरणं सर्वत्र दृश्यते, सर्वक्षेत्रेषु दृश्यते। कारणं शतशः नवीनाः तत्र संस्कृतं पठितुम् आगच्छन्ति, सहस्रशः नवीनतया पठितुम् आगच्छन्ति। ये अन्यक्षेत्रेषु कार्यं कुर्वन्ति ते अपि जनाः संस्कृतं प्रति आकृष्टाः भवन्ति, तत्र संस्कृतं पठितुम् उत्साहं दर्शयन्ति। तथा तदेवं सर्वं विहाय इदानीं राष्ट्रीयशिक्षानीति इति राष्ट्रीय नेशनल् एजुकेशन् पालिसि इदानीं केन्द्रसर्वकारेण प्रकाशिता वर्तते। तत्रापि बहुषु सन्दर्भेषु संस्कृतविषये उल्लेखः अपि आगतः अस्ति। एतत् सर्वेषां संस्कृतज्ञानाम् अस्माकम् अभिमानस्य विषयः। तत्र प्राथमिकविद्यालयशिक्षणे इत्युक्ते हैयर् सेकेण्डरि पर्यन्तं संस्कृतस्य पाठनविषये संस्कृतविषये, तदनन्तरं हैयर् एजुकेशन् मध्ये उच्चशिक्षणक्षेत्रे अपि संस्कृतस्य अध्ययनस्य विषये तत्र बहुषु स्थानेषु तत्र उल्लेखः आगतः। तद् वस्तुतः एका मार्गदर्शिका अस्ति। अर्थात् यत्र यत्र वस्तुतः एजुकेशन् इति सिस्टम् इति अस्ति यत् तत् कन्करेण्ट् लिस्ट् मध्ये भवति इति वस्तुतः प्रान्तानाम् अधिकारः तत्र अस्ति, स्टेट् गवर्न्मेण्ट् अधिकारः। परन्तु स्टेट् गवर्न्मेण्ट् कृते तत्र एक उत्तम मार्गदर्शिका इदानीम् आगता अस्ति। ये कर्तुमिच्छन्ति ते अग्रे बहु कर्तुं शक्नुवन्ति। तत्र संस्कृतज्ञानाम् अस्माकम् उपरि आशया सर्वे पश्यन्तः सन्ति इदानीं। मम भारते ये मित्राणि सन्ति अथवा विदेशमित्राणि सन्ति ते सर्वे आशया सर्वदा पृच्छन्तः सन्ति, वस्तुतः भारते महत् परिवर्तनं जायमानं दृश्यते। तर्हि परिवर्तनं जायमानम् इत्युक्ते परिवर्तनं स्वयं तु न भवति, परिवर्तनं तु अस्माभिः आनेतव्यं भवति।
वयं मलयाल भाषायां वदामः करयन्न कुटिके पालुल्लु मलयाल भाषायां एकं प्रसिद्ध वाक्यमस्ति यत् यावत् पर्यन्तम् अस्माकं ध्वनिः बहिर्नायाति तावत् पर्यन्तम् एतत् परिवर्तनं तु न भवति एतत् सर्वं संस्कृतक्षेत्रे वर्तमानानाम् अस्माकं कार्यत्वरया अस्माकं प्रयत्नेनैव भवति तद्विहाय तु न भवति तदर्थम् अस्माभिः श्रमः करणीयः तदर्थम् अस्माभिः सिद्धता करणीया अस्ति यदा सिद्धता करणीया इत्युक्ते कीदृशी सिद्धता करणीया भवति संस्कृतस्य संस्कृतज्ञानाम् अस्माकं किम् ऐडेण्टिटि इति अस्माकं समाजे कीदृशः परिचयः स्यात् इति प्रथमम् अस्माभिः चिन्तनीयं भवति अत्यन्तं प्राथमिकं कार्यम् अहं वदामि संस्कृतशिक्षणे भागत्रयम् अहं सर्वदा पश्यामि एकं तु भाषाशिक्षणम् इति विषयः द्वितीयः भागः इत्युक्ते शास्त्रशिक्षणम् इति भागः तृतीयः भागः जीवनशिक्षणम् इति भागः संस्कृतमिति भाषा संस्कृतं भाषा इति वदति परन्तु तस्य व्यवहारः नास्ति संस्कृतं भाषा इति वदति संस्कृतस्य कुत्रापि श्रवणमेव न भवति तर्हि स्वाभाविकं सेल्फ् कान्ट्रडिक्षन् भवति एतत् सेल्फ् कान्ट्रडिक्षन् भवति चेत् समस्या का इत्युक्ते संस्कृतस्य विषये आरोपाः आयन्ति एषा भाषा कीदृशी भाषा एतस्य भाषया भाषणं कर्तुं न शक्यते एषा भाषा मृतभाषा एषा भाषा निर्जीवा भाषा इत्यादि इत्यादि आरोपः स्वाभाविकं तत् अरे एकः व्यक्तिः जीवति इत्यस्य लक्षणं किमस्ति इदानीम् अहं जीवामि इत्यस्य लक्षणं किमस्ति मम करचरणादीनां चलनं मम मुखस्य उद्घाटनं मम एतत् सर्वं मम किमस्ति प्रयत्नः भूषणसारे वदति उष्णसारे भवन्तः आमवादजडीकृतकलेपरः इति एकः प्रयोगः तर्हि कश्चन आमवादजडीकृतः इति आमवादं विट् वळरे एन्ता परे कै कालोन् अनकां पश्चात्तर आलेपोले अयाळ् एन्ता चिन्तिक्कणम् एकिने अरिया तस्य मनसि कः विचारः सः किं कर्तुम् इच्छति इति कथं वक्तुं शक्नोति सः कारणं तद् मृतावस्था अस्ति परन्तु सः इति सः जीवति इत्यस्य लक्षणं किमस्ति तस्य करचरणानां चलनं भवति सः किञ्चित् काण्ट्रिब्यूट् करोति तस्य समाजे तस्य लाभः तस्य समाजस्य उपयोगः भवति तत्सर्वं यदा भवति सः जीवति इति झटिति वेल्यू नास्ति यदा पुरातनकाले सहस्ररूप्यात्मकसीत् एकदिनं प्रधानमन्त्रिणा उक्तम् इदानीं सहस्ररूप्यकाणां नोट् इन्वेलिड् इति उक्तम् इदानीं कस्यापि गृहे एकं नोट् पतितमस्ति चेत् तस्य किं वेल्यू अस्ति किमर्थं वेल्यू नास्ति तस्य व्यवहारः नास्ति इति कारणेन संस्कृतस्य विषये महान् आरोपः जातः वस्तुतः अस्माकम् आद्यकालतः अस्माकं प्रयत्नः सः आसीत् इदानीं पश्यतु अस्माकम् एकं विषयं भवन्तः पश्यन्तु वळरे ललितैट्टुळ्ळ उदाहरणं परयामि ञान् ഒരു വിദ്യാർത്ഥി അഞ്ചാം ക്ലാസ്സിൽ സംസ്കൃതം പഠിക്കാൻ ചെയ്തു സഹ ദശമകക്ഷാപര്യന്തം സംസ്കൃതം പഠിതും ഗച്ഛതി തദനന്തരം സഹ ബഹിരായാതി അഞ്ചു വർഷം ഭാഷ പഠിച്ചതിന് ശേഷം ആ ഭാഷയിൽ ഒരു അഞ്ചു വാക്യം പറയാൻ പറ്റില്ലെന്ന് പറഞ്ഞാൽ അതിന്റെ അർത്ഥം എന്താണ് തസ്യ ആശയഃ ഏഷ അസ്തി തസ്യ അഭ്യാസഃ നാസ്തി അഭ്യാസഃ നാസ്തി ഇത്യസ്യ ആശയഃ ന പഠിതവാനേന യദി ഭവന്തഃ